सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्रकलावतं सं भक्तप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये श्रीशैलशृङ्गे विविधप्रसङ्गे श्रीश मुक्तिप्रदानाय च सज्जना अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशम् सज्जनतारणाया सदैव मान्धातृपुरे वसन्तम् ओङ्कारमिसं शिवमेतमीडे पूर्वोत्तरे प्रज्वलिकानि सदा वसन्तम् गिरिजा सुरासुराराधितपादपद्मम् श्रीवैद्यनाथं तमहं नमामि इयं डाकिनि साकिनिकासमाजे निषेव्यमाणं तिषितासमैश्च सदैव भीमा ं तं शङ्करं भक्तहितं नमामि श्रीताम्रपर्णिज्वलराशियोगे निभध्य सेतुं विशिखैरसङ्ख्यैः श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि याम्ये सदं रेतिरं तिरम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापबृन्दं वारणासी श्रीविश्वनाथं शरणं प्रपद्ये सह्यादृशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पातकं पाशुनासं प्रयाति तं त्रयम्बकमी ृपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्षमहोरगार्ढ्यैः केदारमीसं शिवमेकमीडे इलापुरे रम्य समुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावं स्वराख्यं, शरणं प्रपद्ये ज्योतिर्मयद्वादशलिङ्गकानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्ति या फलं तदालोक्य निजं भजेच्छ